ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च। श्रीरूपं साग्रजातं सह गणरघुनाथान्वितं तं सजीवम् साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवम्। श्रीराधाकृष्णपादान् सह गणललिता श्रीविशाखान्वितांश्च। नमो विष्णुपादाय कृष्णप्रस्थाय भूतले श्रीमते भक्तिवेदान्तस्वामिन् इति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे। नमो विष्णुपादाय कृष्णप्रस्थाय भूतले श्रीमते भक्तिसिद्धान्तसरस्वतीति नामिने। श्रीवासभानवी देवी धायिताय कृपाब्धये कृष्णसम्बन्धविज्ञानधायिने प्रभवे नमः। माधुरोज्ज्वलप्रेमाध्या श्रीरूपानुगभक्तिधा श्रीगौरकरुणाशक्तिविग्रहाय नमोऽस्तु ते। नमस्ते गौरवाणी श्रीमूर्तये दीनदारिणे रूपानुगविरुद्धापसिद्धान्तद्वन्तहारिणे। नमो गौरकिशोराय साक्षाद्वैराग्यमूर्तये विप्रालम्बरसाम्भोदे पादाम्बुजाय ते नमः। नमो भक्तिविनोदाय सच्चिदानन्दनामिने गौरशक्तिस्वरूपाय रूपानुगवराय ते। गौराविर्भावभूमेस्त्वं निर्देष्टसजनप्रियः वैष्णवः सार्वभौमौ श्रीजगन्नाथाय ते नमः। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमो महावदन्याय कृष्णप्रेमप्रदायते कृष्णाय कृष्णचैतन्य नाम्ने गौरत्विसे नमः। हे कृष्णकरुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधाकान्त नमोऽस्तु ते। तप्तकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जयतं शुरतौ पङ्गोर्मम मन्दमतेर्गति मत्सर्वस्वपदाम्बुजौ राधा मदनमोहनौ। दिव्याद्वृन्दारण्यकल्पद्रुमदा श्रीमद्रत्नाकरसिंहासनस्थौ श्री श्री राधा श्रीलगोविन्ददेवो प्रेस्तालिभिः सेव्यमानौ स्मरामि। श्रीमन्रासरसारम्भी वंशी वटस्ततस्थितः कर्षन् वेणुस्वनैर्गोपीर्गोपीनाथश्रियेस्तु नः। वृन्दायै तुलसीदेव्यायै प्रियायै केशवस्य च कृष्णभक्तिप्रदे देवी सत्यवत्यै नमो नमः। पञ्चतत्त्वात्मकं कृष्णं भक्तरूपस्वरूपकं भक्तावतारं भक्ताख्यं नमामि भक्तशक्तिकम्। श्रीकृष्ण चैतन्य प्रभु नित्यानन्दा। श्री अद्वैतगदाधारा श्रीवासादिगौरभक्तवृन्दा। हरे कृष्ण कृष्णा कृष्णा हरे हरे, हरे राम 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 हरे हरे।